कपोतपिपीलिकयोः कथा। एकः ग्रामः वर्तते। ग्रामस्य नाम मल्लपुरः। मल्लापुरे एकं मठं वर्तते। तस्मात् पुराणात् मठात् बहिः एका सरिता वहति। सरितायाः तटे अनेकाः वृक्षाः वर्धन्ते। एकः विशालः आम्रः तत्र अपि अस्ति। तस्मिन् विशाले आम्रे अनेकानि मधुराणि आम्राणि वर्धन्ते। वृक्षे एका पिपीलिका वसति। तत्र एकः कपोतः अपि वसति। एकदा पिपीलिका वृक्षात् पतति। सा अधः पतति। वृक्षात् सा सरितायां पतति। अहो दौर्भाग्यं पिपीलिकायाः! वर्षाकालः, जलपूर्णा सरिता शीघ्रं वहति। पिपीलिका अपि सरितायाः जलेन सह वहति। पिपीलिका कपोतम् ईक्षते। पिपीलिका कपोतस्य मित्रम्। कपोतः पिपीलिकायाः मित्रम्। शीघ्रं कपोतः वृक्षस्य पत्रं सरितायाः जले क्षिपतः। पिपीलिका पत्रस्य आधारेण जीवति। तदनन्तरं कपोतः पत्रं सरितायाः तटे आनयति। सः पत्रं तटस्य उपरि स्थापयति। सः पिपीलिकां त्रायते। एकदा एकः मार्जारः तत्र आगच्छति। मार्जारः कपोतं पश्यति। कपोतः न ईक्षते मार्जारम्। मन्दं मन्दं सः कपोतः प्रतिगच्छति। शीघ्रं सः कपोतं मुखेन धरते। पिपीलिका कपोतं पश्यति। सा शीघ्रम् आगच्छति। सा मार्जारं दशति। दुःखेन आश्चर्येण च मार्जारः मुखम् उद्घाटयति। मार्जारस्य मुखात् कपोतः उत्पतति। पिपीलिका कपोतं रक्षति। धन्यवादः।